ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्य अस्माकं क्रमे तत्र 24तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 24तमे पाठे वयं तत्र सर्वादौ सूत्रं पठितवन्तः, मनोरौ वा इति। तस्य सूत्रस्य अर्थः अस्माभिः दृष्टः यत् तत्र मनुशब्दस्य औकारादेशः स्यात्, उदात्तैकारश्च वा, ताभ्यां संनियोगशिष्टः ङीप् च इति। ततः मनोः स्त्री मनायि, मनावि, मनुः इति एतानि उदाहरणानि तत्र साधितानि। ततः वर्णादनुदात्तातोपधात्तोनः इति अग्रिमं सूत्रम् अस्माभिः पठितम्। वर्णवाची यः अनुदात्तान्तः तोपधः तदन्तात् अनुपसर्जनात् प्रातिपदिकात् वा ङीप् स्यात्, तकारस्य नकारादेशश्च इति तस्य अर्थः अस्माभिः दृष्टः। एनि, एता इति उदाहरणद्वयं तत्र साधितम्। एवञ्च रोहिणी, रोहिता इति उदाहरणान्तरम् अपि तत्र साधितम्। तदनन्तरं तदेव नाम वर्णानां तणतिनितान्तानाम् इति फिट् सूत्रेण आद्युदात्तत्वं भवति एतेषां शब्दानाम्। अतः तत्र वर्णानां तणतिनितान्तानाम् इत्युक्तं खलु। आमाम्। तर्हि रोहित इति शब्दः अपि च एत इति च यः शब्दः वर्तते, तयोः शब्दयोः आद्युदात्तत्वम् उक्तं। परिशेषात् अनुदात्तं पदमेकवर्जम् इत्यनेन सूत्रेण तत्र अनुदात्तत्वमपि भवति। अतः कृत्वा अस्य सूत्रस्य प्रवृत्तिः भवति इति कथयितुं फिट् सूत्रम् अत्र स्मृतं तावदेव। तदनन्तरं त्रेण्या शलल्या इति गृह्यं, नाम गृह्यसूत्रे एवं प्रयोगः दृश्यते। त्रीणि एतानि अस्याः इति तत्र बहुव्रीहिः उक्तः। ततः अनुदात्तात् किं श्वेता, अत्र अनुदात्तत्वं न भवति। अतः अत्र ङीप्नत्वे अपि न भवतः इति पठितं। तदनन्तरं घृतादीनाञ्च इति फिट् सूत्रेण अन्तोदात्तत्वं भवति कस्य, श्वेत इति शब्दस्य। अतः एव अन्तोदात्तत्वविधानसामर्थ्यात् अनुदात्तत्वं तस्य न भवति इति कृत्वा ङीप्नत्वेन भवतः इति अभिप्रायः। तदनन्तरम् अकारान्तादेव वर्णवाचकात् तोपधात् अत्र प्रत्ययः भवति इति तत्र दृष्टम्। अतः शितिः स्त्री इत्युक्तं। तत्र शिति इति अकारान्तत्वं न भजते, इकारान्तत्वम् एव अस्य वर्तते इति कृत्वा प्रकृते ङीप्नत्वे न भवतः। ततः परं पिशङ्गादुपसङ्ख्यानम् इति वार्तिकान्तरम् अस्माभिः पठितं। पिशङ्गी, पिशङ्गा नाम अत्र ङीपः उपसङ्ख्यानं कर्तव्यम् इति, अतः विकल्पेन कर्तव्यमिति। अतः पिशङ्गी, पिशङ्गा इति रूपं सिद्धं भवति। एवञ्च असितपलितयोर्न इति अग्रिमं तत्र वार्तिकमस्माभिः पठितं। तत्र असिता, पलिता इति रूपद्वयं तत्र साधितं। ततश्च अग्रे
छन्दसि क्नमेके इति पुनः एकं वार्तिकं तत्र अस्माभिः पठितम्। इदं पठ्यमानं वर्तते छन्दसि क्नमेके इति। एकम् उदाहरणमस्य साधितं। तत्र व्याख्यायाः इमाः पङ्क्तयः गतपाठस्य अन्ते आसन्। छन्दसि क्नमेक इति इदमपि वार्तिकम् असितपलितयोः तकारस्य ङीप् संनियोगेन क्नादेशम् अन्ये आचार्याः इच्छन्ति इत्यर्थः इति तत्र अर्थः उच्यते। वार्तिकस्य उक्तः अर्थः असिक्नीति असिक्नी इति रूपं साधितं। तदनन्तरं तत्र उक्तं मूले असितशब्दात् ङीप् तकारस्य क्नादेशे पररूपे यस्येति च इति अकारलोपः। क्न इति नकारान्तः एव आदेशः इति अन्ये। केचनत्र क्न इत्येव आदेशः अस्ति, एषः नकारान्तः इति अभिप्रयन्ति केचन जनाः। सम्यक्। अतः प्रकृते तत्र एतद् उदाहरणम् अस्य वार्तिकस्य एकम् अस्माभिः गते पाठे साधितम्। अयञ्च 24तमः पाठः अस्माकं क्रमे तत्र सम्पन्नः। अधुना तावत् स्त्रीप्रत्ययप्रकरणस्यास्य 25तमः पाठः अस्माकं क्रमे अग्रे भवति आरब्धः। तत्र 25तमे अस्मिन् पाठे व्याख्यामग्रे अनुसरामः। उक्तवान् पलिक्नी इत्यपि। तत्र मूले पलिक्नी इति उदाहरणं दत्तमस्ति खलु। अतः तत्र मूलशब्दः कः? पलिता वार्तिके परिगणितः खलु। असितपलितयोर्न पलिता इति मूलशब्दः। अतः पलित इति शब्दात् ङीप् प्रत्ययः तकारस्य च क्न इति आदेशः। पलिक्न इ पलिक्नी अपि च यदि क्न इति आदेशः अकारान्तः स्वीकर्तव्यः तर्हि तत्र तस्य यस्य चैतन्येन लोपः वक्तव्यः। यदि न तर्हि सः नकारान्तत्वम् एव भजते, क्लेशः नास्ति। एवं खलु। अग्रे कथयति पलितं जरसा शौक्ल्यम् इत्यमरः। जरसा यत् शौक्ल्यम् उत्पन्नं भवति केशादिषु, अङ्गङ्गलितं पलितं मुण्डम् एवं खलु प्रयुज्यते। तस्य तत्र स्त्रीत्वविवक्षायां पलिक्नी इति रूपम् इति भावः। इत्यमरः अमरकोशे एवं रीत्या दृश्यते इति तत्र उक्तं। सम्यक्। तदनन्तरम् अग्रे उच्यते ननु अवदातः स्थितो गौरः इति कोशात् अवदातशब्दस्य वर्णवाचित्वात्। एवं खलु। कोशे अवदातशब्दः वर्णवाचकः वर्तते। लघावन्ते द्वयोश्च बफशो गुरुः इति मध्योदात्ततया। एवं खलु। अनुदात्तान्तत्वात् तोपधत्वाच्च वर्णादनुदात्तातोपधातो नः इति ङीप्नत्वे स्याताम् इत्यतः। प्रयोगः कः साधनीयः? अवदाता इति। एवं खलु। वस्तुतः अवदात्त इति शब्दः न अवदात इति शब्दः। तस्मात् टापि सति अवदाता इति साधनीयमस्ति। परन्तु तत्र कथम् अनुदात्तातोपधातो नः इत्यस्य तत्र प्रवृत्तिः नास्ति।
इति चेत् तत्र अवदातशब्दस्त्विति मूले उक्तं। पश्यन्तु, अवदातशब्दस्तु न वर्णवाची। अवदातशब्दः यः वर्तते सः वर्णवाचकः नास्ति, किन्तु विशुद्धवाची। परन्तु अयम् अवदातशब्दः विशुद्धवाचकः अस्ति। सम्यक्। तेन अवदाता इत्येव व्याख्याता कथयति, अवदातः सिते पिते शुद्धे इति कोशात् इति। तर्हि पूर्वम् अवदातसितो गौरः इति खलु उक्तं, परन्तु सिते शुद्धे नाम शुद्धार्थे तत्प्रयुक्तं वर्तते इति भावः। कथयति, द्वैपशोधने इत्यस्मात् तप्रत्यये अवदात इति शब्दस्य व्युत्पत्तेश्चेति भावः। द्वैपशोधनार्थे नाम शोधनार्थकः तत्र अयं धातुः भवति इति भावः। अग्रे उच्यते, एतच्च पुंयोगादाख्यायाम् इति सूत्रे भाष्ये स्पष्टं, तत्र इदमुक्तं वर्तते इति भावः। तर्हि तदेव अवदातः स्थितो गौरः इति कोशस्य का गतिः? तत्र वर्णवाचकः वर्तते खलु एषः। कथयति, अवदातः स्थितो गौरः इति कोशस्तु शुद्धत्वसाधर्म्यात् बोध्यः इति। नाम तत्र कोशे नाम तत्र वर्णवाचकत्वं नाम तत्र अवदातः स्थितो गौरः इत्यस्य शुद्धत्वसाधर्म्यं स्वीकर्तव्यं। शुद्धत्वेन साधर्म्यम् अस्य वर्तते। तत्र कीदृशं शौक्ल्यं नाम शुद्धत्वपरकं शौक्ल्यम् इति भावः। नाम साक्षात् वर्णवाचकत्वं स्यात्, परन्तु ततः अपि तत्र मुख्यतया शुद्धार्थः एव तस्य ग्राह्यः। शुद्धेन साधर्म्यं, समानः धर्मः सधर्मः, सधर्मस्य भावः साधर्म्यम् इति तत्र बोध्यम् इति। एवं खलु। अतः एषः वर्णवाचकः न विशुद्धवाचकः वर्तते, धातुनापि व्युत्पन्नः भवति शब्दः। अतः अवदाता नाम अदन्तलक्षणमाश्रित्य तत्र टाबेव विधेयः इति। वर्णादनुदात्तातोपधात्तोनः इति न भवति इति भावः। सम्यक्। इति तत्र कश्चन विशेषः अवदातशब्दे अपि उक्तः आनुषङ्गिकतया प्रकृते। समीचीनम्। ततः अग्रे सूत्रमत्र आरभ्यते। अन्यतो ङीष् इति सूत्रे अन्यतः इति एकं पदं भवति, ङीष् इति च अपरं पदं भवति। अन्यतः इति अव्ययपदं भवति, ङीष् इति च प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति। अन्यशब्दात् तसि प्रत्यये सति अन्यतः इति सिद्ध्यति। सम्यक्। ततः तत्र व्याख्याता कथयति, पञ्चम्यास्तसिः अस्तु तद्धितेषु पठिष्यते तसि प्रत्ययः। अग्रे कथयति, वर्णादिति अनुदात्तादिति तोपधातिति च अनुवर्तते। कस्मात्? वर्णादनुदात्ता तोपधात्तोनः इत्यस्मात् सूत्रादेव खलु। एवं खलु। ततः तत्र कस्मात् अन्यतः इत्यपेक्षायां तोपधात् इति प्रतियोगित्वेन अन्वेति। कस्मात् अन्यः तोपधात् अन्यः, एवं रीत्या प्रतियोगी प्रतियोग्यनुयोगी भावः सर्वोपि उच्यते खलु न्यायादिषु। अतः तोपधात् इति तत्र एवं प्रतियोगित्वेन तिष्ठति इति भावः। नाम कस्मात् अन्यः इति अपेक्षायाम् इति एतादृश अपेक्षायाम्
इतः पूर्वं यः चर्चितः तोपधः तस्मात् अन्यः इति प्रकृते प्रतियोगित्वेन अत्र उपस्थितं भवति। एवं खलु कथयति तोपधापेक्षया अन्यतः इति नाम अयम् अर्थः। तोपधापेक्षया अन्यः एव कश्चन तदाह तोपदभिन्नादिति मूले उच्यते खलु। तोपदभिन्नात् वर्णवाचिनः अनुदात्तान्तात् प्रातिपदिकात् स्त्रियां ङेष् स्यात् इत्युच्यते। एवं किल। अतः तत्र इदानीं तादृशम् उदाहरणं वयं द्रक्ष्यामः यत्र शब्दः वर्णवाचकः एव, अनुदात्तोऽपि अनुदात्तान्तोऽपि अनुदात्तान्तः एवम् अनुदात्तान्तात् प्रातिपदिकात् इत्युक्तं खलु। अनुदात्तान्तोऽपि एवं खलु, परन्तु तोपदः न भवति इति। ततः तत्र उदाहरणं प्रदत्तं कल्माषी इति। व्याख्याता कथयति चित्रवर्णः इत्यर्थः। चित्रं किर्मीरकल्माषशबलैताश्च कर्बुरे इत्यमरः इति। एवं खलु एतदस्ति इति। नाम वर्णवाचकत्वं भवति, एतदर्थं कोशः प्रमाणं भवति। तत्र कोशपङ्क्तिः आगत्य अत्र लिखिता वर्तते, आनीय अत्र लिखिता वर्तते, तावदेव। तर्हि कल्माष इति शब्दात् ङीष् प्रत्ययः भवति। एवं खलु। अपि च अयमपि विशेषः, गतसूत्रेण तु ङीष न ङीप् विहितः। एतेन ङीष् इतः इदानीं केषुचित् सूत्रेषु अग्रे ङीष् वक्ष्यते। कल्माष इ षकारोत्तरवर्ती यः अकारः वर्तते तस्य लोपः भवति। कल्माष इ कल्माषी इति रूपं तत्र सिद्धं भवति। समीचीनं। ततः सारङ्गी इत्यस्ति अग्रे। व्याख्याता कथयति सारङ्गश्शबले त्रिषु इत्यमरः इति। तर्हि सारङ्ग इति शब्दात् ङीष् भवति, सारङ्गी इति सिद्ध्यति। अग्रे कथयति भिषोन्त उदात्तः इत्यन्तोदात्तत्वशङ्कां व्युदस्यति। भिषोन्त उदात्तः इत्युच्यते। किं कथयति लघाविधि इति फिट् सूत्रं पठति मूले। किं लघावन्ते द्वयोश्च बह्वशो गुरुः इति मध्योदात्तावेतौ। एवं खलु। एतत् सूत्रं व्याख्यायां पूर्वं श्रुतं, मूले तु अधुना पठ्यमानं वर्तते। एवं खलु। पूर्वमपि पठितुं शक्यते स्म, यतोहि पूर्वमपि अस्य अपेक्षा अनुभूता एव। एवं किल। अतः व्याख्यायामेव अत्र पठितम् अस्माभिः पूर्वं तु नैव। ततः पूर्वं मनोरौवा नैव वृषाकप्यग्निकुसुकृतानामुदात्तः वृषाकपि इति शब्दपठनवेलायां पठितमासीत्। सत्यं सत्यं। तर्हि तत्र व्याख्याता कथयति एतत् सूत्रं वृषाकपि इति व्याख्यातापि कथयन्नस्ति, पश्यन्तु। एतत् सूत्रं वृषाकपि इति सूत्रव्याख्यावसरे व्याख्यातं, नाम तत्र अर्थः सर्वोपि उक्तः वर्तते। तत्र गत्वा अर्थः तत्र अस्य शक्यः द्रष्टुम् अस्माभिः इति कथयति। समीचीनं। ततः तत्र कृष्ण कपिलेति प्रत्युदाहरणं पृच्छति खलु मूले। प्रत्युदाहरणाय पृच्छति किम् अनुदात्तान्तात् किम् इति।
नाम अनुदात्तान्तः यः शब्दः नास्ति तस्मात् तु एषा व्यवस्था न भवति। कृष्ण कपिला इत्येव भवति। कथयति व्याख्याता फिट्स्वरेण अन्तोदात्तौ इमौ इति भावः। इमौ उभौ अपि फिट्स्वरेण अन्तोदात्तौ भवतः इति। अतः प्रकृते अन्तोदात्तत्वविधानसामर्थ्यात् अनुदात्तान्तत्वं न लभ्यते इति कृत्वा ङीषपि न भवति, टावेव भवति। अदन्तलक्षणं टावेव भवति। कृष्ण कपिला इति रूपद्वयं भवति इति भावः। समीचीनं। फिट्स्वरेण अन्तोदात्तत्वं तु तदेव फिषौन्त उदात्तः इति। तच्च मूले कदाचित् अग्रे पठ्येत। तत्र अपेक्षानुसारम् एतानि फिट् सूत्राणि ग्रन्थकारेण उच्यमानानि भवन्ति। अस्तु, ततः अग्रिमं सूत्रम् अस्माभिः अत्र पठनीयं वर्तते। तच्च एवं षिद्गौरादिभ्यश्च इत्यस्ति। तत्र षिद्गौरादिभ्यः इति एकं पदं भवति, च इति च पदान्तरं भवति। व्याख्याता कथयति ष इति येषान्ते षितः, गौरः आदिः येषान्ते गौरादयः। एवं खलु। बहुव्रीहिसमासः एव अत्र उभयथापि वर्तते, नाम पदद्वये अपि। नाम तत्र समस्तपदे पदद्वयं वर्तते। षित् इति गौरादि इति च अपरं। ष इति यस्य सः षित्, गौर आदिः येषान्ते गौरादयः। अतः तत्र षिच्च गौरादयश्च, षिद्गौरादयः तेभ्यः षिद्गौरादिभ्यः। अतः बहुव्रीहिद्वयगर्भ इतरेतरयोगद्वन्द्वः। एवं खलु। बहुव्रीहिद्वयगर्भेतरेतरयोगद्वन्द्वसमासः अत्र वर्तते। सम्यक्। च इति तु अव्ययपदम् अस्त्येव। तर्हि प्रकृते व्याख्याता कथयति, व्याख्यात्रापि उक्तमेव खलु, गौरः आदिशं गौरादयः, शीतश्च गौरादयश्च इति द्वन्द्वः। अस्तु, अग्रे उदाहरणमस्ति, परन्तु सूत्रार्थः द्रष्टव्यः। सूत्रार्थः यद्यपि स्पष्टः एव, अत्र अन्यतो ङीष् इत्यतः ङीष् इत्यनुवर्तते। प्रातिपदिकात् प्रत्ययः परश्च स्त्रियाम् इत्येते अन्ये च अधिकाराः अत्र लभ्यन्ते। अतः तत्र सूत्रार्थः उच्यते षिद्भ्यः गौरादिभ्यश्च ङीष् स्यात्। नाम षितः ये वर्तन्ते, गौरादिगणे च ये पठिताः वर्तन्ते, तेभ्यः ङीष् इति प्रत्ययो भवति इति। नर्तकी इति रूपं साध्यते। नृतीगात्रविशेषे, परन्तु नर्तकी तु साधनीयं रूपं, परन्तु ततः पूर्वं गौरादिगणे ये शब्दाः पठिताः तानपि एकवारं पठामः किं? महान् गणः अस्ति, तथापि यथा अस्माकं परम्परा अस्ति एव, वयं सर्वत्र गणपाठं पठामः, अतः अत्रापि एकवारं पठामः। गौर, मत्स्य, मनुष्य, शृङ्ग, पिङ्गल, हय, गवय, मुकय, ऋष्य, पुट, तूण, द्रुण, द्रोण, कोकण, काकण, हरिण, कामण, पटर, उणक, आमल, आमलक,
कुबल बिंब बदर कर्करक तर्कार शर्कार पुष्कर शिखंड सलद शष्कंड सनंद सुषम सुषभ अलिंद गुडुल षांडश आढक आनंद आश्वत्थ सृपाट आखक आपच्चिक शष्कुल सूर्य सूर्म शूर्प सूच यूष पूष यूथ सूप मेथ वल्लक घातक सल्लक माल्लक मालत साल्वक वेतस वृक्ष वृष अतस उभय भृंग मह मठ छेद पेश मेद श्वन् तक्षन् अनडुहि अनड्वाहि एषः करणे देह देहलकाकादन गवादन तेजन रजन लवण औद्गाहमानि आद्गाहमानि गौतम गोतम पारक अयस्थूण अयहथूण भौरिकी भौलिकी भौलांगी यान मेध आलंबी आलजी उपलब्धि आलक्षी केवाल आपक आरट नट टोट नोट मूलाट शातन पोतन पातन पाठन पानठ आस्तरण अधिकरण अधिकार अग्रहायनि आग्रहायणि प्रत्यवरोहिणी सेचन सुमंगलात् संज्ञायाम् इति गणसूत्रम् अंडर सुंदर मंडल मंथर मंगल पट पिंड षंड उर्द गुर्द शम सूद औड आर्द्र हृद ह्रद पांड भांडल भांड लोहांड कदर कंदर कदल तरुण तलुन कल्माष बृहत् महत् सोम सौधर्म रोहिणी नक्षत्रे रेवती नक्षत्रे विकल निष्कल पुष्कल कटाच्छ्रोणिवचने पिप्पल्यादयश्च गणसूत्रं पिप्पली हरितकी हरीतकी कोशातकी शमी वरी शरी पृथिवी क्रोष्टु मातामह पितामह इति गौरादिः अयं गणः अपि आकृतिगणः भवति। समीचीनं। ततः अग्रे प्रकृते कथयति व्याख्याता नर्तक्याम् अत्र रूपसिद्धिः कर्तव्या नृतिगात्रविक्षेपे इति धातुः ईदित् धातुः वर्तते। तस्य ईकारः लुप्तः भवति, नाम तस्य इतसंज्ञा भवति, लोपः भवति। ततः शिल्पिने शुन् शः प्रत्ययस्य इति षकारः इत् नाम शिल्पिने शुन् इत्यनेन सूत्रेण शुन् इति प्रत्ययः भवति। नृत् इति धातुः नृत् वु वु कुतः नाम तदेव स्मारयति। शः प्रत्ययस्य इति षकारः इत् एतेन षकारस्य इति संज्ञा भवति, वु इति अवशिष्यते। अतः तत्र वु इत्यस्य स्थाने अक इति आदेशः भवति। नृत् अक गुणः भवति। नर्त् अक व्याख्याता कथयति, व्याख्याता शुनः विषये एव कथयन्नस्ति अग्रे इतोपि हलन्त्यम् इति नकारश्च इत् योर्णाको इति अकादेशः लघुपदगुणः रपरत्वम् नाम योर्णाको इत्यनेन अकादेशः भवति खलु, भूस्थाने अक इति लघुपदगुणः। लघुपदगुणः कस्य धातुः वर्तते यः तस्य नृत् इत्यत्र ऋवर्णस्य अर् इति गुणः भवति। नर्त् अक नर्तक ततश्च ङीप् भवति। नर्तक इति ककारोत्तरवर्ती यः अकारः वर्तते तस्य लोपः भवति। नर्तक ई नर्तकी इति सिद्ध्यति। सम्यक्
अतः तदेव नर्तकशब्दात् ङीप् टापोपवादः, टापोपवादः नाम टापः अपवादः अयं वर्तते। यस्य यदि इकारलोपति बहवः, इकारस्य लोपो भवति। अतः तत्र नर्तक नर्तका नर्तका इ यस्य च नर्तक इ नर्तकी सुप्रत्ययः हल्ङ्यादिनासोर्लोपः नर्तकी इति रूपं तत्र सिद्धं भवति। गौरीति गौरादिगणस्यापि एकम् उदाहरणं तत्र मूले प्रददाति। कथयति श्वेता इत्यर्थः, गौर इति शब्दः भवति। तस्मात् गौरादिगणे पठितत्वात् अस्य शब्दस्य ङीप् इति प्रत्ययः ङीष् इति प्रत्ययः भवति षिद्गौरादिभ्यश्च इत्यनेन। अतः गौर इ रेफोत्तरवर्ती यः अकारः भवति तस्य यस्य च इत्यनेन लोपः भवति, गौरी इति रूपं सिद्धं भवति। सुप्रत्ययः हल्ङ्यादिना तस्य लोपः। श्वेता इत्यर्थः इत्युक्तमेव। अग्रे कथयति फिट्स्वरेण अन्तोदात्तत्वात् अन्यतो ङीष् इति अप्राप्तेः इह विधृति बहवः। फिट्स्वरेण अयमपि शब्दः तत्र अन्तोदात्तत्वं भजते। अतः गतसूत्रेण ङीषः प्राप्तिः न जाता, अतः एतेन सूत्रेण तत्र ङीष् विधीयते इति भावः। समीचीनं। ततः संज्ञाशब्दः वा अयं नाम अयं संज्ञाशब्दः वा अङ्गीकर्तव्यः इति भावः। उमा कात्यायनी गौरी इत्यमरः इति अमरकोशकारेणापि एवम् उक्तं वर्तते इति भावः। दशवर्षा भवेत् गौरी इति स्मृतिः, नाम दशवर्षीया या जायते तस्याः गौरी इति तत्र स्मृतिषु उच्यते। नाम तादृशी कन्यका गौरी इत्युच्यते। अग्रे अनड्वाहि अनडुहीति इत्युच्यते। रूपद्वयं साधनीयमस्ति, तदर्थं मूले वार्तिकं तत्र एकम् उक्तं। तच्च वार्तिकमेव भवति। अनडुहः स्त्रियाम् आं वा, नाम अनडुः इति यः शब्दः वर्तते तस्मात् स्त्रीत्वविवक्षायाम् अनडुः इत्यस्य शब्दस्य स्त्रीत्वविवक्षायाम् आं विकल्पेन भवति। आम् आगमः एषः वर्तते। व्याख्याता कथयति अनडुहः स्त्रीत्यर्थः इति अत्र अर्थो वर्तते। कथयति अनो वहति इति यौगिको वा, अनः वहति एवं रीत्या यौगिकः अपि अयं शब्दः भवितुमर्हति, व्युत्पादयितुं शक्यते इति भावः। तादृशी व्युत्पत्तिः च अनडुः शब्दपठनवेलायाम् अस्माभिः पूर्वं विस्तरेण पठितैव। कथयति अग्रे गौरादिगणे निपातनादेव ङीषि आं विकल्पः। गौरादिगणे अयं शब्दः निपातितः वर्तते। तथापि तत्र नाम निपातनसामर्थ्यादेव ङीषि परतः आं विकल्पः नाम आमः विकल्पो भवति इति भावः। अतः अनडुः नैव अनडुः ङीष् इति भवति खलु। अनडुः इ इत्यवस्थायाम् आम् अस्ति मित्, अतः मिदचोन्त्यात् परः इति परिभाषाबलात् अनडुः इति डकारोत्तरवर्ती यः उकारः वर्तते ततः परतः आगत्य अयम् आम् आगत्य तिष्ठति आ इति। अतः अनडु आ इ यण् भवति। अनड्वा इ हकारः तु तथैव अस्ति खलु। अनड्वाह इ इति व्याख्याता कथयति। एवञ्च अनडुहः स्त्रियाम् आं वेति वक्तव्यमिति वार्तिकं न कर्तव्यमिति भावः इति। खलु कुतः इदं वार्तिकं न कर्तव्यं नाम तत्र व्याख्यातरा खलु इदमुच्यमानं वर्तते। गौरादिगणे निपातनादेव ङीषि आं विकल्पः, नाम निपातनवशादेव ङीषि परतः अत्र आं विकल्पः भवति। अतः
गौरादिगणे निपातनवशादेव आम् विकल्पः अपि अत्र कर्तुं शक्यते इति कृत्वा इदं वार्तिकं न क्रियते चेदपि चिन्ता नास्ति, क्लेशो नास्ति। एतद् वार्तिकं विनापि कार्याणि सेत्स्यन्ति इति भावः। अपेक्षिता रूपसिद्धिः या वर्तते सा सेत्स्यति इति अत्र विषयः। ततः गणसूत्रम् एकं वर्तते। गणपाठपठनवेलायाम् इदं गणसूत्रं दृष्टं खलु, अस्माभिः श्रुतं खलु, पिप्पल्यादयश्च इति इत्यस्ति। कोऽर्थः कथयति? तत्र पदच्छेदः तु स्पष्टः अस्ति। पिप्पल्यादयः, पिप्पली आदौ येषां ते, अथवा सः एवं येषां ते शब्दाः पिप्पल्यादयः भवन्ति इति भावः। च इति अव्ययपदं भवति, इति चापि अव्ययपदं भवति। तत्र कथयति व्याख्याता, अत्र गौरमत्स्यमनुष्यशृङ्गगवयहयमुकय गौतम अनड्वाहि अनडुहि तरुणतलुनशोन इति पठित्वा पिप्पल्यादयश्च इत्युक्त्वा पिप्पली हरीतकी कोशातकी पृथिवी मातामही इत्यादि पठितम् इति। तदस्माभिः गणपाठः कृतः अपि आसीत्, परन्तु इति एवं सर्वत्र पठितमिति उक्तम्। अग्रे कथयति, तत्र पिप्पली शब्दस्य जातिवाचित्वे अपि नियतस्त्रीलिङ्गत्वात् ङीषो प्राप्तेरिति ङीषः अप्राप्तेः इह पाठः। पिप्पली शब्दः यः वर्तते जातिवाचकत्वं तस्य वर्तते, तथापि नित्यस्त्रीलिङ्गत्वात्, नाम नित्यस्त्रीलिङ्गत्वात् ङीषः अप्राप्तेः इह पाठः वर्तते। तत्र जातेरस्त्रीविषयादयोपधात् इति यत् सूत्रं वर्तते खलु, तत्र नाम नियतस्त्रीलिङ्गः एव शब्दः नापेक्षितः भवति, जातिवाचकः। जातेरस्त्रीविषयात् अस्त्रीविषयात् इति तत्र उच्यते। तच्च अग्रे पठित्वा अस्माकं स च विषयः अग्रे स्पष्टः भविष्यति, यदा वयं जातेरस्त्रीविषयादयोपधात् इति सूत्रं पठिष्यामः तदा। समीचीनम्, अस्तु। एवं तर्हि तत्र तस्य यदि एकवारं वयं सूत्रार्थं विचारयामः तदा स्पष्टता भवति, कस्य जातेरस्त्रीविषयादयोपधात्। तत्र उच्यते, जातिवाचि यन्न स्त्रियां नियतम् अयोपधं ततः स्त्रियां ङीष् स्यात् इति उच्यते। इदं खलु प्रकृते तु अस्य नियतस्त्रीलिङ्गत्वमस्ति एव, नाम नित्यतया स्त्रीलिङ्गे अयं शब्दः वर्तते, पिप्पली इति शब्दः। अतः ङीष् न प्राप्यते जातेरस्त्रीविषयादयोपधात् इत्यनेन, अतः अप्राप्तौ अत्र पाठः कृतः वर्तते इति भावः। सम्यक्। अग्रे कथयति, श्वन् शब्दस्य तु ऋन्नेभ्यः इति ङीपि प्राप्ते ङीषर्थः इह पाठः वर्तते। अथ इह पाठः इत्येव व्याख्यायाः पङ्क्तिः अस्ति। वर्तते इति तु मया स्वयमेव उक्तं। नाम श्वन् शब्दस्य तु, नाम श्वन् शब्दः अपि अत्र यः पठितः वर्तते, ऋन्नेभ्यः ङीपिति ङी प्राप्ते, नाम नान्तलक्षण ङीप् खलु प्राप्तः भवति। अतः ङीषर्थः इह पाठः, नाम ङीष एव भवतु, ङीप् न भवतु, तदर्थं श्वन् शब्दः अत्र पठितः इति भावः। स्वरे विशेषः इति कथयति। स्वरे तु तत्र विशेषः भवत्येव इति। तदनन्तरम् अग्रे तत्र उच्यते, आकृतिगणो यम् इति। गौरादिरित्यर्थः, नाम आकृतिगणः अस्ति। अत्र शब्दानाम् एषा एव निश्चितिः वर्तते, नाम एषा एव सङ्ख्या निश्चिता वर्तते। यथा सर्वादिगणे 35 शब्दाः एव वर्तन्ते, अत्र तथा नास्ति।
अत्र तु आकृतिगणः वर्तते, एवं जातीयाः अन्येपि प्रयोगाः अत्र अन्तर्भावयितुं शक्यन्ते इति भावः। एवं खलु कथयति पिप्पल्यादेः अवान्तरगणत्वे प्रयोजनं चिन्त्यम्। पिप्पल्यादिः अवान्तरगणः कृतः वर्तते, तत्र अवान्तरगणकरणत्वे का वा विवक्षा स्यात् इति भावः। एवं खलु अतः पिप्पल्यादयश्च इत्युक्तं खलु, तर्हि तेन तत्र तदेव पिप्पली, हरितकी, कोशातकी, शमी, वरी, शरी, पृथिवी नाम एतेभ्यः अपि शब्देभ्यः ङीष् प्रत्ययः भवति इति भावः। परन्तु पृथक्तया गणस्य कर्तव्यस्य अपेक्षा का आसीत् तद्विषये तु चिन्तनीयमेव वर्तते। यतोहि गौरादिगणे पठितः चेत् गौरादिगणपठितसामर्थ्यादेव एतेभ्यः पिप्पल्यादिभ्यः गणेभ्यः शब्देभ्योऽपि तत्र ङीष् भवितुमर्हति स्म खलु, वा न वा? अतः तत्र नाम अवान्तरगणत्वं यद् प्रकृतिः वर्तते तत्तु निश्चयेन चिन्तनीयमेव वर्तते इति भावः। भाष्यादिषु अथवा अन्यत्र क्वचित् यदि अभविष्यत् निश्चयेन कथयति स्म व्याख्यातापि, परन्तु एतेनापि अत्र नोक्तम्, अतः द्रष्टव्यम्। तत्त्वोधिन्याम् अस्ति क्वापि इति अन्वेषणीयं, न दृश्यते सद्यः, कदाचित् कृतः स्यात् स्थलान्तरे अयं विचारः। अतः तत्र एवम् एतावान् विषयः अस्मिन् गणसूत्रे अपि अत्र भवति। इदानीं वयम् अग्रे कांश्चन विशेषान् पठिष्यामः। तत्र कथयति व्याख्याता, मत्स्यशब्दात् गौरादित्वात् ङीषि विशेषं दर्शयितुम् आह। मत्स्यशब्दः यः वर्तते तस्य गौरादिगणे पठिताः ये सन्ति शब्दाः तेषां शब्दानाम् अपेक्षया कश्चन विशेषः वर्तते इति भावः। अतः तत्र सूत्रमग्रे पठ्यते। सूत्रं च भवति एवं: सूर्यदिक्ष्यागस्त्यमत्स्यानां य उपधायाः इत्यस्ति। तत्र सूर्यश्च नाम अत्र आदौ पदपरिचयः प्राप्तव्यः। सूर्यदिक्ष्यागस्त्यमत्स्यानाम् इति एकं पदं भवति, षष्ठ्यन्तम् इदं पदं भवति, षष्ठीविभक्तेः बहुवचनान्तम् इदं पदं भवति। यः इति द्वितीयं पदं भवति, उपधायाः इति तृतीयं पदं भवति। प्रथमस्य पदस्य विग्रहं पश्यामः। सूर्यश्च तिष्यश्च अगस्त्यश्च मत्स्यश्च सूर्यतिष्यागस्त्यमत्स्याः तेषां सूर्यतिष्यागस्त्यमत्स्यानाम् एवम् इतरेतरयोगद्वन्द्वः अत्र भवति। यः इति तत्र यः प्रयोगः यद् अग्रिमं रूपं वर्तते तत्र षष्ठी वर्तते। य इति व्यञ्जनरूपस्य षष्ठीविभक्तेः एकवचनान्तमिदं वर्तते। व्याख्याता कथयिष्यति। ततश्च प्रकृते उपधायाः इति तु तदेव षष्ठ्यन्तं वर्तते। अतः प्रकृते अङ्गस्य, यतोहि षाष्ठम् इदं सूत्रं तत्रापि चतुर्थे पादे च अस्ति। अतः तत्र प्रकृते अङ्गस्य भस्य इति अधिकारद्वयम् अनुवर्तते। व्याख्याता कथयति, ढे लोपो कद्वाः इत्यतः लोपः इत्यनुवर्तते। समीचीनं। यः इति षष्ठी, यः इत्यत्र षष्ठीविभक्तिः वर्तते, तदुक्तमेव। अङ्गस्य इति अधिकृतम् अवयवषष्ठ्यन्तं,
अङ्गस्य इति अधिकारद्वारा यल्लभ्यते तद् अवयवषष्ठ्यन्तं वर्तते। तच्च उपधायाम् अन्वेति न उपधया तत्र तस्य सम्बन्धः वर्तते इति भावः। ततः अङ्गस्य उपधाभूतः यः यकारः तस्य लोपः स्यात् इति लभ्यते इति। एवं खलु। ततः कथयति अग्रे सूर्यतिष्या गस्त्यमत्स्यानाम् इत्यपि अवयवषष्ठ्यन्तं यकारे अन्वेति। नाम यकारेण सह एतेषामपि अन्वयः वर्तते। न तु अङ्गविशेषणम्, अङ्गस्य विशेषणत्वेन तु नोपतिष्ठन्ते। तदाह अङ्गस्येत्यादिना मूले सूत्रार्थः द्रष्टव्यः। अङ्गस्य उपधायाः यस्य लोपः स्यात् सः चेत् यः सूर्याद्यवयवः इति। सः यदि सूर्यादि अवयवभूतः भवति तर्हि सूर्यादि शब्दाः ये पठिताः वर्तन्ते सूत्रे तेषाम् अवयवभूतः सः भवतु इति षाष्ठमिदं सूत्रं वर्तते। तत्रापि चतुर्थपादे ऊनपञ्चाशदुत्तरशततमम् इदं सूत्रं वर्तते खलु। तदेव इदानीम् अग्रे तु व्याख्याता वार्तिकमेकं कथयन्नस्ति। भवतु पठामः। मत्स्यस्य ज्ञां तत्र मूले यद् वार्तिकम् आरब्धं तत् प्रति व्याख्यात्रा इङ्गितं कृतम्। एवं खलु। तत्र वार्तिकस्य अर्थः कः? मत्स्यस्य ज्ञाम् एवं खलु। नाम मत्स्य इति शब्दस्य यः यकारलोपः वर्तते सः यकारलोपः नी प्रत्यये परतः भवति इति तत्र उक्तम्। यद् सूत्रस्य अर्थः यः कृतः तेन किमुच्यते? अङ्गस्य उपधायाः यस्य लोपः स्यात् सः चेत् यः सूर्याद्यवयवः सः चेत् यकारः यः अर्थात् यकारः सः चेत् यकारः सूर्याद्यवयवः भवति तथा इति उच्यते। सम्यक्। तर्हि व्याख्याता कथयति तेनेह न मत्स्यस्य इदं मात्स्यम् इति। अयं मत्स्य शब्दस्य यकारलोपः ङीप् परतः एव भवति। मत्स्यस्य ज्ञाम् इत्युक्तमेव खलु। मानवः अतः तदेव मात्स्यं मत्स्यस्य इदम् अत्र मत्स्य इति शब्दात् अण् इति प्रत्ययः भवति। अण् तु ङीप् नास्ति, अतः प्रकृतेपि यकारलोपः न भवति। मात्स्यम् इत्यत्र यकारस्य श्रवणं भवति, परन्तु ङीपि तु परतः। एवं खलु। तत्र मत्स्य इति शब्दस्य यकारस्य लोपः भवति इति अत्र ग्रन्थकर्तुः अभिप्रायः। अत्र पुनः एकं वार्तिकं वर्तते। किं व्याख्याता तत्र इङ्गितं करोति? सूर्यागस्त्ययोश्छे च ज्ञाञ्च इति। तत्र मूले उक्तं खलु सूर्यागस्त्ययोश्छे च ज्ञाञ्च इति। एवं खलु। तत्र सूर्यश्च तिष्यश्च अगस्त्यश्च मत्स्यश्च सूर्यतिष्यागस्त्यमत्स्याः तेषां सूर्यतिष्यागस्त्यमत्स्यानाम् इति एवं षष्ठ्यन्तं मूले अस्ति एव। तस्य एव विग्रहः अत्र कृतः। एवं खलु। छे च ज्ञाञ्च इति उक्तम्। छे परतः ङी प्रत्यये परतः च इति उक्तम्। तत्र व्याख्यात्रा तु अन्यानि रूपाणि एव उच्यमानानि सन्ति। मूले यद् रूपं प्रदत्तं वर्तते तदस्माभिः पठनीयं वर्तते। परन्तु सूर्यागस्त्ययोश्छेश्च ज्ञाश्च इत्यस्य
वार्तिकस्य अर्थः ज्ञातो वा सः मुख्यः वर्तते। नाम सूर्य यः शब्दः वर्तते तस्य यकारलोपः कदा भवति, यदा परतः छ प्रत्ययः भवति। अगस्त्य इति शब्दस्य यकारलोपः तदा भवति यदा ङी इति प्रत्ययः च परतः भवति इति भावः। सम्यक्। ततः तत्र सुरीयः सूरी इति उदाह्रियते। मूले तावत् मत्सी इति प्रदत्तं वर्तते। नाम आदौ सर्वेपि नियमाः अथवा कस्मात् कस्मिन् अर्थे भवति इति उक्त्वा ततः परं मत्सी इति रूपम् उक्तं वर्तते। परन्तु ततः परम् इदानीं सूर्यागस्त्योश्छेजज्ञाञ्च इति यदुक्तं खलु, ततः अनन्तरम् इतोपि एकं वार्तिकं वर्तते। किं? तिष्यपुष्ययोर्नक्षत्राणि यरोपिति वाच्यम् इति। नाम तिष्य पुष्य इत्यनयोः नाम तिष्यपुष्ययोर्नक्षत्राणि यलोप इति वाच्यम्। अर्थात् तत्र नक्षत्रेण युक्तः कालः सन्धिवेलादृनक्षत्रेभ्यो ण इति विवक्षिते नक्षत्रसम्बन्धिनि अणिपरतः तिष्यपुष्ययोर्यलोपः इत्यर्थः इति तत्र उच्यते। सम्यक्। इति अस्यापि वार्तिकस्य अर्थः अस्माभिः ज्ञातः। यद्यपि अस्य आवश्यकता तत्र अन्येषां शब्दानां निर्माणाय अस्माकं भविष्यति। तिष्य पुष्य इत्यादि चर्चा यदा तत्र भविष्यति तदा तद् वार्तिकं प्रयुक्तं भविष्यति। तिष्यपुष्ययोर्नक्षत्राणि यलोप इति वक्तव्यं। नाम यकारस्य लोपः वक्तव्यः। नक्षत्रात् भिन्नार्थे तु यकारलोपः नापि स्यात्। एवं कृत्वा सर्वेपि नियमाः वार्तिकमाध्यमेन युगपदादौ वार्तिकस्थाः नियमाः एव उक्ताः अत्र। एवं खलु। इदानीं क्रमशः उदाहरणानि वक्ष्यति। समीचीनं। ततः तत्र मूले यद् एकम् उदाहरणं दत्तं वर्तते तद्विषये पश्यामः। मत्स्यस्य ञाम् इत्यस्ति। सम्यक्। नैव तन्न क्षन्तव्यः। मत्सी इति उदाहरणं यद् वर्तते, मत्स्यस्य ञाम् इत्यस्य तद् उदाहरणं भवति। तर्हि मत्स इति शब्दात् तदेव ङीष् इति प्रत्ययः भवति। एवं किल? यद्यपि व्याख्याता अपि अस्मिन् विषये अग्रे वदिष्यति। तर्हि अग्रे वदिष्यति। तर्हि क्रमेण वयम् इतः प्राक्तनीं बालमनोरमां पठामः खलु। तिष्येति इत्यतः पश्यामः। नक्षत्रेण युक्तः कालः। नैव, ततः अपि पूर्वमेका पङ्क्तिः मया त्यक्ता खलु। सूर्यागस्त्योश्छेजज्ञाञ्च इत्यत्र पश्यन्तु। सूर्यः, सूरी, आगस्तीयः, अगस्ती। अयं सूर्य इति शब्दः वर्तते खलु नक्षत्रे, तत्सम्बद्धम् इदम् उदाहरणं वर्तते। अतः सूरीयः सूरी तद्विषये तु नाम वार्तिकादिषु अस्ति खलु सूर्यागस्त्योश्छेजज्ञाञ्च इति। एवं खलु। अतः तदपि अत्र बुद्धौ स्थापनीयं। तर्हि प्रकृते ङी इति प्रत्ययः भवति एव खलु स्त्रीत्वविवक्षायाम्। अतः सूर इत्यस्मात् शब्दात् ङी इति प्रत्ययो भवति। सूर ई। ततः तदेव नैव शब्दः कः? सूर्या इति अस्ति। सूर्य ई। आम्, तर्हि सूर्यः इति तु भविष्यति, परन्तु आदौ सूरी इति रूपं साधनीयं। तर्हि कथं? सूर्य ई इत्यवस्थायां यकारलोपः केन? तिष्यपुष्योर्नक्षत्राणि यलोप इति वाच्यम् इति। एवं खलु। नैव, एतेन तत्र सूर्यागस्त्योश्छेजज्ञाञ्च इत्येतेन। अतः सूरी इति रूपं सिद्धं भवति। नाम यकारलोपः जायते सूर्य इति शब्दे। तर्हि अ इति खलु अवशिष्यते।
तस्य च यस्य च इत्यनेन नाम तत्र विद्यमानः यः अकारः वर्तते तस्य यस्य च इत्यनेन लोपः भवति सूर् इ सूरी इति रूपं तत्र सिद्धं भवति एकम्। सुरीयः इति अपरम् एवं खलु। परन्तु तत्र सुरीयः इति यद् रूपं वर्तते खलु, यतोहि सूत्रेण किमुच्यते, अङ्गस्य उधायाः यस्य लोपः स्यात् सः चेत् सूर्याद्यवयवः नाम सूर्य इत्यस्य अवयवभूतः भवेत् इति भावः। अग्रे किमुक्तम्, आम्, सूर्यागस्त्योश्छेचङ्याञ्च छ इत्यस्य उदाहरणमस्ति खलु सुरीयः इति, यच्च मया त्यक्तम् अत्र मूले अपि न प्रदत्तं वर्तते, नाम अग्रे पृष्ठे दत्तं वर्तते। अस्तु, सुरीयः इत्यत्र तदेव सूर्य इति शब्दात् छ प्रत्ययः भवति, तस्य इय इति आदेशः भवति। सूर्य इत्यत्र यः यकारः वर्तते तस्य यकारस्य लोपः भवति, अतः सूर् इय सुरीय एवं खलु। तत्र वस्तुतः सूर्यस्य इदम् एतादृशः वा अथ सूर्यस्य अयम् एतादृशः अर्थः कल्पनीयः। तत्र तदेव छ प्रत्ययः भवति। सूर्य छ स्थाने इय इति आदेशः, सूर्य इय। सूर्य इत्यत्र यः वर्तते अकारः तस्य अकारस्य नैव सूर्य इय इति भवति खलु, यकारस्य लोपः सूर इय। तदनन्तरं यस्य च इत्यनेन अकारस्य लोपे सति सूर् इय सूरीय, सुप्रत्ययः सस्य ऋत्वविसर्गः सति सुरीयः इति अपि रूपं सिद्धं भवति। व्याख्यात्र सुरीयः इति पूर्वं प्रदत्तं, नाम वार्तिक क्रमानुरोधेन एव तेन सम्यगेव तत्र, यतोहि वार्तिके उच्यते खलु किं सूर्यागस्त्ययोश्छेचङ्याञ्च इति खलु। अतः तत्र छ प्रत्ययस्य विषये इदम् उच्यमानं वर्तते। ङी इत्यस्य पश्चादुच्यमानं वर्तते सूरी इति रूपेण वस्तुतः। अस्तु, कथञ्चित् केनापि क्रमेण अपि उदाहरणानि तु उपस्थापयितुं शक्यन्ते एव। सूर्यतिष्य इति अस्ति अग्रे खलु, तत्र तिष्येति इति अग्रे पठिष्यते, नाम इदं वार्तिकम् अत्र पठिष्यते। अतः तत्र अगस्त एतस्मादपि छ भवति। सूर्यागस्त्ययोश्छे इत्युक्तं खलु, नैव सूरि इति एवम् अगस्ति इति पश्चादस्ति खलु। आम्, अगस्तीयः अगस्ती इति आदौ साधयामः। छ प्रत्ययपक्षे अगस्ता, ततः छ प्रत्ययः, छ स्थाने इ आदेशः, सः छ प्रत्ययः अग्रे तद्धितेषु पठिष्यते कस्मिन् कस्मिन् अर्थे भवति इति। अतः अगस्त ईय तकारोत्तरवर्ती यः अकारः वर्तते तस्य लोपः, अगस्त ईय अगस्तीय, ततः सुप्रत्ययः सस्य ऋत्वविसर्गः सति अगस्तीयः इति रूपं सिद्धं भवति। तदनन्तरं तदभावपक्षे अगस्ती इति अन्यच्च रूपं भवति। सम्यक्, तत्र तदेव ङीपि ङीषि इदं रूपं भवति एवं खलु। परन्तु प्रकृते ङी केन वक्तव्यः, अगस्त्यस्य स्त्री इति यदि वक्तव्यं तर्हि तु पुंयोग ङीष् अत्र प्राप्तः भवति खलु, अतः सः ङीष् अत्र परिगणनीयः। यकारलोपः भवति, उभयत्र यकारलोपविशेषः एव अत्र अस्ति, अतः अगस्त ई अकारलोपः अगस्त ई अगस्ती इति रूपम् अत्र सिद्धं भवति। सम्यक्, अग्रे किमपि कथ्यते नेह सौर्यं, तद् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र स्त्रीप्रत्ययप्रकरणस्य अयं पञ्चविंशतितमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः। षड्विंशे तमे पाठे अग्रे
अत्र विद्यमानानां वार्तिकानामेव उदाहरणानि आदाय पुनः उपस्थिताः भवामः। नमः सर्वेभ्यः श्रोतृभ्यः।